श्रीराम द्वादशनामस्तोत्रम्। ओम अस्य श्रीराम द्वादशनामस्तोत्रमहामन्त्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रदेवता श्रीरामचन्द्र प्रीत्यर्थे जपे विनियोगः। प्रथमं श्रीधरं विद्यात्, द्वितीयं रघुनायकं, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकं, पंचमं लोकपूज्यां च, षष्ठमां जानकीपतिं, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं जलधश्यामं, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दं, द्वादशं सेतुबन्धनम्। द्वादशैतानि नामानि यत्पठेत् शृणयान्वितः, अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव संग्रामे अग्नौ भयनिवारणम्, ब्रह्महत्यासुरापानं गोहत्यादिनिवारणम्, सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणम्, ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेधशतं पुण्यं ब्रह्मलोकं गमिष्यति। इति श्रीस्कन्दपुराणोत्तरखण्ड उमामहेश्वरसंवादे श्रीरामचन्द्र द्वादशनामस्तोत्रं संपूर्णम्। ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే ఈ వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. మీరు లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.